रत्नैर्कल्पितमासनं हिमजले स्नानं च देव्याम्बरं नानारत्नविभूषितं मृगमदा मोदान्वितं चन्दनं जातीचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिदे पशुपतिं हृत्कल्पितं गृह्यतां सौवर्णेनवरत्नगण्डरचिते पात्रे घृतं पाय भक्षम् पञ्चविदम् पयो ददियुतम् रम्बाफलम् पानकम् शाकानामयुतम् जलम् रुचिकरम् कर्पूरगण्डोज्ज्वलम् ताम्बूलम् मनसा मया विरचितम् भक्त्यो प्रभो स्वीकरू। छत्रं चामरयोर्युगं यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधा तत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजागृहाणा प्रभो आत्मा त्वां गिरिजामति सहचर प्राणशरीरं शरीरम् गृहम् पूजा ते विषयोपभोगरचना निद्रः समाधिस्थिति साङ्कारपदयो प्रदक्षिणविधि स्तोत्राणि सर्वा गिरो यद्यत्कर्म करोमि तत्तदखिलं शम्बोतवाराधनम् पराचरणकृतं वा वाक्यजं कर्मजं वा श्रवणनयनजं वा मानसं वा अपराधं विहितमेतं जय जय करुणाब्धे श्री महादेव सिंभो